शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति तनीया सम्पासुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकान् विकलं बहत्येनं शौर्ये कथमपि सहस्रेण शिरसां हरः संशुद्ध्यैनं भजति भसिदोद्धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिधरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां द्रष्ट्रा मुररिपुवराहस्य भवति त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगण त्वमेका नैवासि प्रकटितवराभित्यभिनय भयात्रातुं दातुं फलमपि स वाञ्छासमधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वाम् आराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वानन्ता रतिनयनलेयेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता धनुः पौष्पं मौर्ये मधुकरमये पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनुरथो तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गत्ते लब्ध्वा जगदिदमदङ्गो विजयते क्वणः काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणुवपि ददाना करतले पुरस्तादास्ताम्नः पुरमतितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्या कतिचन चिदानन्दलहरीं महिं मूलाधारे कमपि मणिपूरे हुतवहं सितां स्वाधिष्ठाने हृदि मरुदमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भीत्वा कुलपथं सहस्रारे पद्मे सहरसि पत्या विहरसे सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसान्मायमहस अवाप्य स्वां भूमिं भुजगनिवमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणे चतुर्विस्त्रे कण्ठे शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि मौलाः प्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलाश्रीत्रिवलयो त्रिरेखाभिः सार्धं तव चरणकोणा परिणताः त्वदीयं सौन्दर्यं तुहि न गिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्चि प्रवृतया यदा लोक्युत्क्याद अमरललनायान्ति मनसा तपोभिर्दुष्प्रापाप् अपि गिरिसायुज्य पदवीं नरं वर्षीयासं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमुधावन्ति शतशः गलद्वेणीबन्धा कुचकलशविस्त्रस्तशिचया हठात्तृट्यत्काञ्चो विगलितदुकूलायोतय चितौ षट्पञ्चाशत् द्विसमधिकपञ्चाशदुदुके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवि द्विंशत्त्रिंशन् मनसि च चतुष्षष्टिरिति मयूखास्तेषाम् अपि उपरि तव पादाम्बुजयुगं मयूखासस्तेषाम् अपि परि तव पादाम्बुजयुगं
शरज्योत्स्ना शुद्धां शशियुतजटाजूटमुकुटां वरत्रासत्राण स्फटिकघटिका पुस्तककरां सकृन्नात्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरीणापणितय कवीन्द्राणां चेतः कमलवलबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं वीरेञ्ची प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममीं सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिर्वशिन्याद्याभिस्त्वा सहजननि सञ्चिन्तयति यो सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणी श्रीश्चरणिभिर्दिवां सर्वां मुर्वीम् अरुणिमणिमग्नां स्मरति यो भवन्त्यस्त्यस्त्रस्यन् वनहरिणशालीननयनाः सहोर्वश्यावश्या कतिनगीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हराधं ध्यायेद्यो हरमैषिते मन्मथकलां सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रविन्दुस्तनयुगां किरेन्तीं भङ्गेभ्यो किरणनिकुरुम्भामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरं प्लुष्टां दृष्ट्या सुखयति सुधाधारधिरया कटिल्लेखा तन्वी तपनशशिवैश्वानरमयीं निषण्णां षण्णां कप्युपरिकमलानां तव कलां महापद्माटव्या हृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमाह्लादलहरीं भवानी त्वं दासे मयि वितरदृष्टिं च करुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यो तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्दब्रह्मेन्द्र कुटमकुटनीराजितपदां त्वया रत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भो अपरमपि शङ्के ऋतमभूत् यदेतत्त्वं द्रूपं सकलमरुणाभं त्रिनयन कुचाभ्यामानम्रं कुटिलशशिचूडालमुकुटं जगत्सु ते दाता हरिरवतिरुद्रक्षपयति तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिव सुतस्तवाज्ञामालम्ब्य क्षणचलितयोर्भूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे सिता ये ते संशन् मुकुलितकरोत्तंसमुकुटाः।